नमस्कारः। मणिका संस्कृत अभ्यासपुस्तकस्य अनुशिक्षणे स्वागतम्। 12 अभ्यासः प्रचलति। एतस्य अभ्यासस्य अस्मिन् तृतीये भागे वयं तृतीयाविभक्तेः विषये इतोपि पठिष्यामः। एतत् चित्रं पश्यन्तु, वाक्यं च शृण्वन्तु। बालकः शुनकेन साकं गच्छति। साकम् इति अव्ययम् अस्ति, यस्य अर्थः भवति के साथ। साकम् इति अव्ययस्य योगे अपि तृतीया विभक्तिः एव भवति। अतः एव वाक्ये शुनकेन इति पदे तृतीया विभक्तिः अस्ति। अग्रिमं वाक्यं पश्यन्तु। गौः शावकेन सार्धं चलति। सार्धम् इति अपि अव्ययम् अस्ति। एतस्य अव्ययस्य अर्थः अपि के साथ इति भवति। सार्धम् इति अव्ययस्य योगे अपि तृतीया विभक्तिः एव भवति। अतः एव वाक्ये शावकेन इति पदे तृतीया विभक्तिः अस्ति। अग्रे वाक्यम् अस्ति, लक्ष्मणः रामेण समं वसति। समम् इति अपि अव्ययम् अस्ति। एतस्य अव्ययस्य अर्थः अपि के साथ इति भवति। समम् इति अव्ययस्य योगे अपि तृतीया विभक्तिः एव भवति। अतः एव वाक्ये रामेण इति पदे तृतीया विभक्तिः अस्ति। अन्तिमं वाक्यम् अस्ति, राक्षसः देवेन सह न शोभते। सः इति अपि अव्ययम् अस्ति। एतस्य अव्ययस्य अर्थः अपि के साथ इति एव भवति। सः इति अव्ययस्य योगे अपि तृतीया विभक्तिः एव भवति। अतः एव वाक्ये देवेन इति पदे तृतीया विभक्तिः अस्ति। अधुना क-स्तम्भस्य शब्दैः सह ख-स्तम्भस्य शब्दानां मेलनं कृत्वा वाक्यानां रचनां कुर्वन्तु। यथा क-स्तम्भे प्रथमः शब्दः अस्ति नद्यः इति। ख-स्तम्भे द्वितीयः शब्दः अस्ति नदीभिः इति। द्वयोः शब्दयोः मेलनेन वाक्यस्य निर्माणं कर्तुं सः इति अव्ययस्य आवश्यकता भवति। नद्यः नदीभिः, अत्र सः इति अपि योजयामः। नद्यः नदीभिः सह इति भवति। अधुना अत्र अहं वाक्यं पूर्णं कर्तुम् इतोपि मिलित्वा प्रवहन्ति इति पदद्वयं योजयामि। सम्पूर्णं वाक्यं तदा एवं भवति। नद्यः नदीभिः सह मिलित्वा प्रवहन्ति। इदानीम् एवमेव अन्येषां शब्दानां मेलनं कृत्वा प्रदत्तवाक्येषु रिक्तस्थानानां पूर्तिं कुर्वन्तु। रिक्तस्थानम् अस्ति उत्पतन्ति। द्वयोः स्तम्भयोः क्रमशः चटकाः चटकाभिः इति शब्दौ स्तः। वयं चटकाः चटकाभिः इति द्वाभ्यां पदाभ्यां सह सः इति अव्ययं योजयित्वा रिक्तस्थाने पूरयामः। चटकाः चटकाभिः सह उत्पतन्ति इति वाक्यं भवति। अग्रिमं रिक्तस्थानम् अस्ति वृक्षेषु कूर्दन्ति। द्वयोः स्तम्भयोः क्रमशः प्लवङ्काः प्लवङ्कैः इति शब्दौ स्तः। प्लवङ्काः प्लवङ्कैः इति द्वाभ्यां पदाभ्यां सह सः इति अव्ययं योजयित्वा रिक्तस्थाने पूरयामः।
प्लवङ्काः प्लवङ्कैः सह वृक्षेषु कूर्दन्ति इति वाक्यं भवति। अग्रे अस्ति पुष्पेषु भ्रमन्ति। द्वयोः स्तम्भयोः क्रमशः भृङ्गाः भृङ्गैः इति शब्दौ स्तः। भृङ्गाः भृङ्गैः इति द्वाभ्यां पदाभ्यां सह इति अव्ययं योजयित्वा रिक्तस्थाने पूरयामः। भृङ्गाः भृङ्गैः सह पुष्पेषु भ्रमन्ति इति वाक्यं भवति। अग्रे शब्दौ स्तः शिशवः शिशुभिः इति। अधुना भवन्तः स्वयमेव सम्पूर्णस्य वाक्यस्य निर्माणं कुर्वन्तु। आम्, उत्तमम्। शिशवः शिशुभिः सह क्रीडन्ति। अन्ते अस्ति सखायः सखिभिः इति। अत्र किं वाक्यं भवितुमर्हति? आम्, सखायः सखिभिः सह पठन्ति इति वाक्यं भवति। एवं प्रकारेण वयं ज्ञातवन्तः यत् साकं, सार्धं, समं, सह इत्यादीनाम् अव्ययानां योगे अपि तृतीया विभक्तिः भवति। अधुना केषाञ्चित् छात्राणाम् अधोलिखितं संवादं पठन्तु। एते छात्राः पठनं कृत्वा क्रीडां समापितवन्तः। अधुना गृहं गच्छन्ति। काचित् बालिका सुरुचिं पृच्छति, सुरुचे, विद्यालयस्य समयः जातः। अद्य त्वं कथं गृहं गमिष्यसि? सुरुचिः वदति, अहं बस्यानेन गृहं गमिष्यामि। सुरुचिः केन गच्छति? आम्, सम्यक्, सुरुचिः बस्यानेन गच्छति। वयं पश्यामः यत् बस्यानेन इति पदे तृतीया विभक्तिः अस्ति। अस्माभिः येन गमनं क्रियते तत्रापि तृतीया विभक्तिः भवति। मोहिनी, त्वं वद, कथं गमिष्यसि? मोहिनी वदति, अहं द्विचक्रिकया गमिष्यामि। अत्रापि मोहिनी गमनं करोति। मोहिनी कया गमिष्यति? द्विचक्रिकया गमिष्यति। द्विचक्रिका माध्यमेन गम्यते, अतः द्विचक्रिका इति पदे तृतीया विभक्तिः अस्ति। अधुना राधिका वदति, अहं तु पित्रा सह गमिष्यामि। वाक्ये सह इति अव्ययम् अस्ति खलु, अतः एव पित्रा इति तृतीया विभक्तेः पदम् अस्ति। राधिके, इदं वद, केन यानेन गमिष्यसि? राधिका वदति, अहं त्रिचक्रिकया गमिष्यामि। त्रिचक्रिका माध्यमेन गम्यते, अतः त्रिचक्रिकया इति तृतीया विभक्तेः पदं वाक्ये प्रयुक्तम्। भानो, त्वं वद। भानुः वदति, अहं तु पादाभ्यां गमिष्यामि। अत्र पादमाध्यमेन गम्यते, अतः पादाभ्याम् इति तृतीया विभक्तेः द्विवचनस्य पदम् अस्ति। अधोलिखितं वाक्यं पश्यत। तेन यानेन को लाभः यत् न चलति। अर्थात् यत् यानं न चलति तत् व्यर्थम् एव भवति। तेन दीपेन किं प्रयोजनं यत्र तैलं नास्ति? अर्थात् यस्मिन् दीपे तैलं नास्ति सः दीपः व्यर्थः एव भवति। उपरि लिखितयोः वाक्ययोः मध्ये को लाभः, किं प्रयोजनम् इत्यादयः शब्दाः आगताः। आम्, को लाभः, किं प्रयोजनम् इत्यादीनां योगे अपि तृतीया विभक्तिः भवति। अधुना को लाभः, किं प्रयोजनम्
इत्यादि प्रयोगं कृत्वा रिक्तस्थानानां पूर्तिं कुर्वन्तु। तृतीयाविभक्तेः मूलशब्दः कोष्टके प्रदत्तः अस्ति। प्रथमतया तेन यत्र न गम्यते। कोष्टके मार्ग इति शब्दः अस्ति। एतस्य तृतीयाविभक्तेः पदं रिक्तस्थाने पूरयामः। तेनैव सह को लाभः अथवा किं प्रयोजनम् इत्यपि योजयामः। वाक्यं भवति तेन मार्गेण को लाभः यत्र न गम्यते। एवमेव अस्मिन् वाक्ये को लाभः इत्यस्य स्थाने किं प्रयोजनम् इत्यपि योजयितुं शक्नुमः। यथा तेन मार्गेण किं प्रयोजनं यत्र न गम्यते। अग्रिमम् अस्ति तेन यत्र न दृश्यते मुखम्। कोष्टके दर्पण इति शब्दः अस्ति। यस्य च दर्पणेन इति तृतीयायां विभक्तौ भवति। को लाभः इत्यपि योजयामः। वाक्यं भवति तेन दर्पणेन को लाभः यत्र न दृश्यते मुखम्। अग्रे अस्ति तेन यत् भ्रान्तिं जनयति। पुस्तकशब्दस्य पुस्तकेन इति तृतीया विभक्तिः भवति। किं प्रयोजनम् इति मध्ये योजयामः। वाक्यं भवति तेन पुस्तकेन किं प्रयोजनं यत् भ्रान्तिं जनयति। अग्रे अस्ति तेन यत् दीनेभ्यः न दीयते। अधुना स्वयमेव वदन्तु अत्र किं वाक्यं भवेत्। आम्, सम्यक्। तेन धनेन को लाभः यत् दीनेभ्यः न दीयते। पञ्चमं वाक्यम् अस्ति तेन येन परहितं न क्रियते। आम्, अत्र वाक्यं भवति तेन जीवनेन किं प्रयोजनं येन परहितं न क्रियते। इदानीम् अन्तिमं पूरयन्तु तेन यत् न आचर्यते। वाक्यं भवति तेन ज्ञानेन को लाभः यत् न आचर्यते। अधुना मिश्रितप्रश्नानाम् अभ्यासं कुर्मः। अत्र वाक्येषु उत्तराणि लिखितानि सन्ति। भवन्तः स्थूलपदानि आधृत्य प्रश्ननिर्माणं कुर्वन्तु। उदाहरणार्थं यथा भगिनी भ्रात्रा सह आपणं गच्छति। अस्मिन् उत्तरे स्थूलं पदम् अस्ति भ्रात्रा इति। अहं भ्रात्रा इति पदम् आधारीकृत्य उत्तरस्य प्रश्ननिर्माणं करोमि। भगिनी केन सह आपणं गच्छति इति प्रश्नः भवति। प्रश्ननिर्माणार्थं वयं पश्यामः यत् स्थूलस्य पदस्य स्थाने किम् इति शब्दस्य प्रयोगः कृतः अस्ति। स्थूलपदे या विभक्तिः यच्च वचनम् अस्ति किं शब्दे अपि सा एव विभक्तिः तदेव च वचनम् अस्ति। यथा भ्रात्रा इति पदं तृतीया विभक्तेः एकवचने अस्ति। तथैव केन इति पदे अपि तृतीया विभक्तिः एकवचनं च अस्ति। केन इति पदे किम् इति शब्दः अस्ति इति वयं जानीमः एव। भवन्तः एवमेव अधोलिखितानां प्रश्ननिर्माणं कुर्वन्तु। प्रथमम् अस्ति त्वं सूचिकया वस्त्रं सीव्यसि। अत्र स्थूलं पदम् अस्ति सूचिकया इति। एतस्य स्थाने किम् इति शब्दस्य प्रयोगं कृत्वा प्रश्ननिर्माणं कुर्मः। पश्यन्तु, सूचिकया इति पदं कस्मिन् लिङ्गे अस्ति? आम्, उत्तमम्। सूचिकया इति आकारान्तस्त्रीलिङ्गशब्दस्य
एकवचनस्य पदम् अस्ति। एवमेव एतस्य स्थाने किम् इति शब्दस्य स्त्रीलिङ्गस्य तृतीया विभक्तेः एकवचनस्य एव पदम् अपेक्षितम् अस्ति। तत् पदं भवति कया इति। एवं तर्हि प्रश्नः भवति, त्वं कया वस्त्रं सीव्यसि इति। अग्रिमं वाक्यं भवति, विद्यां विना जीवनं पशुतुल्यं भवति। अत्र स्थूलं पदं भवति विद्याम् इति। विद्याम् इति द्वितीया विभक्तिः अस्ति। अतः प्रश्नः भवति, कां विना जीवनं पशुतुल्यं भवति? अग्रे वाक्यम् अस्ति, भिक्षुकः आशया गृहद्वारम् उपसर्पति। स्थूलपदम् अस्ति आशया इति। एतत् पदं तृतीया एकवचने अस्ति। तर्हि प्रश्नः कः भवेत्? आम्, उत्तमम्। एतस्य उत्तरस्य कृते प्रश्नः भवति, भिक्षुकः कया गृहद्वारम् उपसर्पति। अग्रिमम् उत्तरम् अस्ति, तस्य पिता वायुयानेन विदेशं गच्छति। वायुयानेन इति स्थूलपदे तृतीया विभक्तिः अस्ति। अतः प्रश्नः भवति, तस्य पिता केन विदेशं गच्छति इति। अग्रे अस्ति, सः 3 रूप्यकैः बस्चीटिकां क्रीणाति। एतस्य उत्तरस्य प्रश्नं निर्मातुं कतिशब्दस्य प्रयोगं कुर्मः। प्रश्नः भवति, सः कतिभिः रूप्यकैः बस्चीटिकां क्रीणाति। उत्तरम् अस्ति, वृद्धः लगुडेन चलति। प्रश्नः भवति, वृद्धः केन चलति? अग्रिमम् उत्तरम् अस्ति, वयं नेत्राभ्यां पश्यामः। एतस्य कः प्रश्नः भवितुं शक्नोति? आम्, सम्यक्। वयं काभ्यां पश्यामः इति प्रश्नः भवति। अन्तिमम् उत्तरम् अस्ति, लता पुष्पैः शोभते। लता कैः शोभते इति प्रश्नः भवति। अस्मिन् 12 अभ्यासे वयं क्रमशः एतान् विषयान् ज्ञातवन्तः। क्रियां कर्तुं यत् परमसाहाय्यकं भवति तत् करणं भवति। तस्मिन् करणे च तृतीया विभक्तिः भवति। यथा गोविन्दः वाहनेन गच्छति। अत्र वाहनं करणम् अस्ति। तस्मिन् करणे च तृतीया विभक्तिः अस्ति। अनन्तरम् अस्माभिः पठितं यत् हीन, विना इत्यादि योगे अपि तृतीया विभक्तिः भवति। यथा विद्यया हीनः नरः न शोभते। जलेन विना जीवनं न शक्यते। कथं ज्ञायते इति लक्षणे अपि तृतीया विभक्तिः भवति। यथा कषायवस्त्रेण ज्ञायते यत् अयं सन्न्यासी अस्ति। मानचित्रेण ज्ञायते यत् इदं भारतम् अस्ति। अलं योगे अपि तृतीया विभक्तिः भवति। यथा अलं कोलाहलेन, अलं हासेन। साकं, सार्धं, समं, सह इति योगे अपि तृतीया विभक्तिः भवति। यथा रामेण साकं लक्ष्मणः वनं गच्छति। सीतया सार्धं रामः विराजते। सर्वैः समम् ईश्वरः अस्ति। आहारेण सह क्षीरम् अपि अस्ति। येन गम्यते इति योगे अपि तृतीया विभक्तिः भवति। यथा प्रधानमन्त्री वायुयानेन गच्छति। बालकः द्विचक्रिकया गच्छति। को लाभः, किं प्रयोजनम्
इति योगे अपि तृतीया विभक्तिः भवति। यथा वृथा वार्तालापेन को लाभः, तेन यानेन किं प्रयोजनं यत् न चलति। एवं प्रकारेण तृतीया विभक्तेः प्रयोगः अस्माभिः कथं कुत्र कुत्र च कर्तुं शक्यते इति वयं पठितवन्तः। द्वादशस्य अभ्यासः तृतीयः च भागः अत्र समाप्तः भवति। अग्रिमे अनुशिक्षणे पुनः मिलामः। धन्यवादः।